ॐ भद्रम् कर्णीभिः शृणुयामदेवा भद्रम् पश्चिमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टु वा सस्तनूभिः व्यशेमदे Tina. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् घृतम् वच्मि सत्यम् वच्मि अवत्वम् माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् दक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मा पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मय त्वम् आनन्दमयस्त्वम् ब्रह्ममय त्वम् सच्चिदानन्दात्